समेतुत विश्वतत्त्वमवृष्ण्यं भवावाजस्य सङ्गते क्षीरस्नानं समर्पयामि क्षीरस्नानान्तरं शुद्धोदकेन स्नापयिष्येत् ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमां भवोद्भवाय नमः शुद्धोदकस्नानं समर्पयामि दध्नास्नापयिष्येत् ॐ दधिक्रावण्णो अकारितं जिष्णोरस्वस्य वादिनः सुरभिनो मुखाकरस्प्रणायोगुं चितारिसत दधिस्नानं समर्पयामि दधिस्नानान्तरं शुद्धोदकेन स्नापयिष्येत् ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुद्धोदकस्नानं समर्पयामि घृतेन स्नापयिष्येत् ॐ शुक्रमधिज्योतिरजिते ज्योतिदेवो वत्सवितोत्वना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्नानं समर्पयामि घृतस्नानान्तरं शुद्धोदकेन स्नापयिष्येत् ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शुद्धोदकस्नानं समर्पयामि मधुना स्नापयिष्येत् ॐ मधुवातारुतायत मधुक्षरन्ति सिन्धवः माध्वीर्नश्चन्तोषधि मधुनक्तमुतोषधि मधुमत्पार्थिवगुम्रजः मधुद्योरस्तु नः पिताः मधुवान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुस्नानं समर्पयामि मधुस्नानान्तरं शुद्धोदकेन स्नापयिष्येत् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् शुद्धोदकस्नानं समर्पयामि शर्करा स्नापयिष्येत् ॐ स्वादुपवस्वदिव्याय जन्मने स्वातुरिन्द्राय चोभितुनाम्ने स्वातुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः शर्करास्नानं समर्पयामि शर्करास्नानान्तरं शुद्धोदकेन स्नापयिष्येत् ॐ ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शुद्धोदकस्नानं समर्पयामि क्षीरं दधिकृतं चैव मधुशर्करयान्वितं पञ्चामृतं गृहाणे वा जगन्नाथ नमोऽस्तु ते कुलपञ्चामृताभिषेकस्नानं महाभिषेके विनियोगः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्ति
पतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां वक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानववशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्ततिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं सत्यत्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रुद्धम् एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुम्हिता सन्धिः सैषा गणेशविद्या गणकर्षिः निचरति गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारिणं वरदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवातकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरवरदमूर्तये नमो नमः एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो प्रातरदीयानो रात्रिकृतं पापं सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमतर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यय्यं
काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्रञ्जपति स विद्यावान् भवति इत्यतरगणवाक्यम् ब्रह्माद्यावरणं विद्यात् न विवेति कदाचनेति यो दूर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साज्यः समिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवचस्वी भवति सूर्यग्रहे महानग्नां प्रतिमासन्निधो वाजत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्यपनिषतो सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप् छन्दः श्रीशङ्करशरणमूर्तिस्वरूपो योचावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदाशिवप्रसाद सिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ॐ दर्शपौर्णमासात्मने तर्जनीभ्यां नमः ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः ॐ निरोढवसुगन्धात्मने अनामिकाभ्यां नमः ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः ॐ सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपौर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वसट ॐ निरोढवसुगन्धात्मने कवचाय ॐ ज्योतिष्ठोमात्मने नीतत्रयाय वौषट ॐ सर्वकृत्वात्मने अस्त्राय पट भूर्भुवस्सुरोमि दिग्वन्दः ध्यानम् आपातालनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकावृतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रो विसिञ्चेत् शिवम् ब्रह्माण्डो व्याप्तदेहा भजते मरुचा भासमाना भुजङ्गैः कण्ठे कालाकपर्दा कलितशशिकला छण्डकोदण्डहस्ताः त्रक्षा रुद्राक्षघोष प्रणतभयहरा साम्बवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकृतिविभवा न प्रयच्छन्तु सौख्यं कैलासशिखरे रम्ये शङ्करस्य शिवालये देवता तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु तञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे भक्त्यश्च मे यतश्च भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे शोच्च मे प्रसोच्च मे तीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घा
मदानि सकुंस सस्तिष्वे देवासूक्तवाच पृथिवीमातर्मामाहि कुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो वाचमुद्याच कुंसत्सो सेण्यां मनुष्येभ्यस्तं मा देवावन्तु शोभाये पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमो भगवते वासुदेवाय ॐ नमस्ते रुद्रमन्यबहुतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैषु शिवतमा शिवं बभूवते धनुः शिवासरभ्या या तव तया नो रुद्रमृणया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशं काविचाकसी यामिषं गिरिशं तहस्ते विवर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसे कुरु सञ्जगत शिवेन वचसा त्वा गिरिशाक्षा वदामसि यदा नः सर्वमिज्जगदयक्ष्मकुं सुमनासत अध्यवोचदधिवक्ता प्रथमो देभ्योऽभिषक मयि गुश्च सर्वाञ्चम्बयन् सर्वाः च यातु धान्यः असो यस्ताम्रो अरुणौ तव सुमङ्गलः ये चेमागुं रुद्राविदो दिक्षुश्रिता सहस्रतो वैशाखुं मेढयीमहे व्योमसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदार्यः उतैनं विश्वाभूतानि च दृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुचे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्नियोर्जां याश्च ते हस्तै च वपराता भगवो वपा अवतत्य धनुष्वगुं सहस्राक्षसते सुदे निशीर्य शल्यानामुका शिवो नः सुमना भव विज्यन्दनुःकपर्दिनो विशल्यो बाणवागुं अनेशन्नस्य च वाभुरस्य निषङ्गतिः याते हेतिर्मीदुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयच्मया परिभुजा नमस्ते अस्त्वायुधाय नाकृताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अतो येषु दिष्टवारे अस्मन्निदेहितं श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे च नान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय कृषिमते पतीनां पतये नमो नमो बभ्युषाय विद्यादिनेन्नानां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता योषधीनां पतये नमो नम उच्चे गोसाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः समानाय निव्यादिनां पतये नमो नमः ककुभाय निषङ्गिने
तेनानां पतये नमो नमो निसंगिनै सुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्रकाविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो नमो शिवद्भ्यो प्रकन्तानां पतये नमो नमः उष्णीचिने गिरिचराय कुलुञ्चानां पतये नमो नमः इसुमद्भ्यो धन्वाविभ्यश्च भो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आयच्छद्भ्यो विसर्जद्भ्यश्च भो नमो नमो स्यद्भ्यो विद्यद्भ्यश्च भो नमो नमः चीनेभ्यश्च यानेभ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमः तिष्ठद्भ्यो गद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च भो नमः नमः व्याधिनीभ्यो विविध्यन्ते यश्च भो नमो नमो गणाभ्यस्रगुंहतेभ्यश्च भो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च भो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यश्च भो नमो नमः क्षत्रभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो प्रकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नमः शुक्रभ्यो धन्वक्रभ्यश्च भो नमो नमो मृगयुभ्यः स्वनिभ्यश्च भो नमो नमः स्वभ्यः स्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेताय च नमः सहस्राक्षाय च शतधन्वने च गिरिताय च शिबिभिष्टाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्चीयते च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः चवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सौभ्याय च प्रतिशर्याय च नमो क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुसेनाय च सुरताय च नमः सूराय च बभिन्दते च नमो परमिने च बरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमसाय च नमो दूताय च प्रहिताय च नमो निसंज्ञने च सुधिमते च नमः तीक्ष्णीतवे च युधिने च नमः स्वायुधाय च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च तरस्याय च नाद्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्य च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हर हर नमः सोमाय च रुद्राय च नमः ताम्राय द्रुणाय च
च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च मय कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च साध्याय च नमः सत्याय च सैन्याय च नमः शिखत्याय च प्रभास्याय च नमः हिरण्याय च प्रपत्याय च नमः किगुं शिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेट्याय च नमः काट्याय च गौपरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णसद्याय च नमः पगुरमाणाय च विघ्नते च नमः आक्किदते च प्रक्किदते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमामि भक्तेभ्यः द्रापे अन्धसत्पथे दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां मभेर्मारोमो येषां किञ्चन ममत याते रुद्रस्य वातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः समसद्विवते चतुष्पदे विश्वं पुष्टग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृते क्षयद्वीराय नमसा विधेमते यक्षं च योच्चमनुराय च पिता तदस्याम तव रुद्रप्रणीतो मानो महान्तमुत मानो अर्भकं मानौक्षन्तमुत मानौक्षितम् मानो बधिर्पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मानः युचिमानो गोसुमानो अश्वे स्वरीरिषः वीरान्मानो रुद्रभामिदो बधिरविस्मन्तो नमसा विधेवते आरार्ते गोग्नौत पूरुषग्ने क्षयद्वीराय सुं नमस्मे ते अस्तु रक्षा च नोऽधि च देव ब्रूयदा स नः शर्म यक्षद्विवरः कहिर्सुतं गर्तदैसवानं मृगन्न भीम मुपहत्तुमुग्रं मृडाचरित्रे रुद्रस्तवानो हन्यन्ते अस्मन्निवपन्तो सेनाः परिणो रुद्रस्य हेतर्वृणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुस्वमीढ्भस्तोकायतनयाय मृडया मीढुस्तमशिवतमः शिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृत्तिं वसानाच पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रशा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेजागुं सहस्रयोजने वदन्वानि तन्वसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवासतिकण्ठाः सर्वाधक्षमाचराः नीलग्रीवासतिकण्ठादिवगुं रुद्रा उपसृताः
ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाचक्रपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु विवतो जनाना ये पदां पतिरक्षयेन वृताय व्यदः ये तीर्थानि प्रचरन्ति श्रकावन्तो निसङ्गिनः य एतावन्तश्च भूयागुं सश्च दिशो रुद्रावितस्थिरे ते चागुं सहस्रयोजने वदन्वानि तन्मचे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि ये सामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर् दशोदीचीर् दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विस्मायश्च नो त्वेष्टितं भोजं वेदधामि ॐ नमः शिवाय ॐ नमो नारायणाय त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नयो अप्सुयो सधीशयो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्य दन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशो मनसाय रुद्रं नमोभिर्देवमसुरं दुवस्य नयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेदजोयगुं शिवाभ्यमर्चनः ये ते सहस्रमयुतं पाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वा नवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्वे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनां नेनाप्यायस्व सदा शिवो ॐ अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नेर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे दानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे जैत्यञ्च माधिपत्यञ्च मे मन्युश्च मे भामश्च मे भश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे भस्मा च मे द्रागुह्या च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे सोक्तञ्च मे सुकृतञ्च मे भित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथञ्च मरुद्धञ्च मरुद्धिश्च मे क्लप्तञ्च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे घर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रसोच्च मे क्षीरञ्च मे लयच्च मे मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे
सूता च मे सुदिनं च मे ऊर्च मे सौन्द्रता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सद्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च महोद्विद्यञ्च मे रयच्च मे रायच्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णञ्च मे पूर्णतरं च मे क्षितिश्च मे कोयवाश्च मे नञ्च मे क्षुच्च मे व्रीहयच्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे हल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवच्च मे नवच्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च महापश्च मे भीरुधश्च मे ओषधयश्च मे कृष्टपच्यञ्च मे कृष्टपच्यञ्च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मे हेमश्च मे हितिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे शिनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मेऽन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मेधाभ्यश्च मेऽधिपतिश्च महुपागुंसुश्च मेऽन्तर्यामश्च महेन्द्रवायवश्च मे महेत्रावरुणश्च महाश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च महाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मे तिग्रास्याश्च मे द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे इद्मश्च मे वर्हिश्च मे वेदिश्च मे दिट्नियाश्च मे सुजश्च मे चमसाश्च मे ग्रावाणश्च मे सर्वश्च महुपर्वाश्च मे दिशवने च मे द्रोणकलशश्च मे वायुव्यानि च मे पूतभ्रश्च महादवनीयश्च मे नाग्रीध्रञ्च मे हविर्धानञ्च मे ग्रहाच्च मे सदश्च मे पुरोडासाच्च मे पचताच्च मे वव्रतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तां ऋक्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे त्रपश्च मरुतश्च मे व्रतञ्च मे अहोरात्रयो वृष्ट्या बृहद्दतन्तरे च मे यज्ञेन कल्पेतां गर्भाच्च मे वत्साच्च मे त्रविश्च मे त्रवी च मे द्वितीयवाच्च मे द्वितीयौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वसा च मर्चवच्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च मायुर् न कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुस्सोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां
वाग्यज्ञेन कल्पताम् महात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे शौच मे द्वादश च मे त्रयोदश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षड्विंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे वाजश्च प्रथवश्च पिजश्च क्रतश्च शुभश्च पूर्धाजवृष्णियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च क्रीडादेवहोर्मनुर्यज्ञनीर्बृहस्पतिरुक्ता मदानि सगुंसि सद्विश्वे देवासो तवाच पृथिवीमा चरमा माहिगुंसे मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुंसुत्सोचेण्यां मनुष्येभ्यस्तं मा देव अवन्तु शोभाये पितरो नुमदन्तु ॐ शान्ति शान्ति शान्ति